देवता ब्राह्मण हरिहर गुरुजन्नजनिधोऽस्मिन् वर्तमान व्यावहारिकचान्द्रमानिना श्री विश्वावसनाम संवत्सरे दक्षिणायने हेमन्तऋतु पौष्यमासे कृष्णपक्षे एकादश्यां वातरस्तु वातरः सौम्यवासरे शुभनक्षत्रे शुभयोगे शुभकर्णे एवङ्गनविशेषणविशिष्टायां शुभातिथौ श्रीमान् गोत्रः विश्वं विष्णुर्वषट्कारो भूतभव्यभवत्प्रभुः भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदान्नेता प्रधानपुरुषेश्वरः तस्य ते पवित्रपते पवित्रपते ते तस्य ते पवित्रपते ते पवित्रपते पवित्रपते ते पवित्रपते पवित्रेण पवित्रेण पवित्रपते ते पवित्रपते पवित्रेण